अथ गणपति अथर्वशीर्ष ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरे अङ्गे स्तुष्टुवासस्तनूभिः व्यसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। हरि ओम। नमस्ते गणपतये। तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखण्डं ब्रह्मासि तं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवत्तमं वक्तारं श्रोतारं दातारं धातारं अवानुचारं शिष्यम् अवपश्चातात अवपुरस्तात अवोत्तरातात अवदक्षिणातात अवचोर्ध्वातात अवदनतात सर्वतोमां पायी पायी सम्मन्तात तम वाङ्मय स्तंकन्मय तम आनंदमय तम ब्रह्ममय तम सच्चिदानंदवादित्योऽसि तम प्रत्यक्ष ब्रह्मासि तम ज्ञानमय विज्ञानमय असि। सर्वजगतं ततो जायते सर्वजगतं तत्त्वस्तिष्ठति सर्वं जगतं तलेमस्ति सर्वं जगतं प्रत्येति तम भूमिरापनोलोनोवा तम चत्वारि वाक्पदानि तम गुणत्रयातीतः तम देहत्रयातीतः तम कालत्रयातीतः तम मूलाधार अस्तित्वस्य नित्यं तम शक्तित्रात्मकः त्वां योगिनो जायते नित्यं तम ब्रह्मा तम विष्णु तम रुद्र तम इंद्र तम अग्नि तम वायु तम सूर्य तम चंद्रमा तम ब्रह्म भूर्भुवस्सर्वं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुर्सितं तारेण रुदम् एतत् मनुष्यरूपं गकारः पूर्वरूपम् अकारः मध्यमरूपम् अनुस्वारः चान्तरूपं बिन्दुरुद्रूपं नादसन्धानं संहितासन्धे शैषा गणेशविद्या गणगुरुषे निश्चितगायत्रीछन्दः गणपतिर्देवता। ओम गणपतये नमः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुरस्तं पाशमकुशधारणं प्रथम चौर्धम अस्तेर्विमाणं मूषकगजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवासं रक्तरञ्जनरिक्ताङ्गं रक्तपुष्पैः भक्तानुकम्पितं देवं जगत्कारणं मच्युतम् आविर्भूतं च कृष्णातो प्रकृते पुरुषात् परम् एवं दैत्यनित्यं स योगियोगिनां वरः। नमो व्रात्पतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने श्रीसुताय श्रीवरदमूर्तये नमो नमः। सरस्वती एतत्तत्त्वशीर्षयो अधीते स ब्रह्मभुवाय कल्पते स सर्वतः सुखमेजते स सर्वविघ्नेन बाध्यते स पञ्चमहापापात्तमुच्यते सायमध्याह्नो दिवसकृतं पापं नाशयति प्रातर्ध्याह्नो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयोजनो अपापो भवति सर्वत्राध्याह्नो अविघ्नो भवति धर्मात् कामं मोक्षं च विन्दति इदम् अथर्वशीर्षं न देयम् जो यदि मोहदाशति स पापयान् भवति सहस्रावर्धनात् यं यं कामोदिते तं तम्नेन साधयेत अनेन गणपतिमेव सिञ्चति स वाग्मी भवति चतुर्थं संवदति स विद्यावान् भवति इत्यतरुणवाक्यं ब्रह्मधारणं विदात् न विवेति कदाचनेति यो ध्रुवं कुरेर्यजति स वैस्तर्वणोपमो भवति यो लार्यर्जति स यशोवान् भवति स मेघावान् भवति यो मोदकसहस्रनिर्जति स वाञ्छितफलमाप्नोति यो साध्यसमीप्तिर्जति स सर्वं लभते स सर्वं लभते। अष्टब्रह्मणान् सम्यक् ग्रहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहमानभ्यां प्रतिमा सन्निधौ वाजवत्वा सिद्धमन्त्रो भवति महाविघ्नात्ममुच्यते महादोषात्ममुच्यते महापापात्ममुच्यते स सर्वं विद्वति स सर्वविद्वति यः एवं वेदोपनिषदः शान्तिमन्त्र। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरे अङ्गे स्तुष्टुवासस्तनूभिः व्यसेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम सहनाववतु सनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै। ओम शांति शांति शांति।